अश्वस्य मेधस्य शिरः सूर्यश्चक्षुर्वातः प्राणो ज्ञातमग्निर्वैश्वानरः संवत्सर अश्वस्य मेधस्य द्यौः पृष्ठमन्तरिक्षमुदरम् पृथिवीपाजस्य दिशः पार्श्वे अवान्तरदिशः परिषवर्तवोऽङ्गानि मासाश्चार्धमासाश्च पर्वाण्यहोरात्राणि प्रतिष्ठा नक्षत्राण्यस्थीनि नागोमाद्यसान्योवध्यज्ञसिकता सिन्धवो गुदायकृच्चक्लो मानश्च पर्वता ओषधयश्च वनस्पतयश्च लोमान्युद्यन्पूर्वार्धोनिम् लोचन् जघना यद्विजृम्भते तद्विद्योतते यद्विधूनुते तत्स्तनयति यन्मेहति तद्वर्षति वा वेपास्य वापे अहर्वा अश्वम् पुरस्तान्महिमान् वजायत तस्य पूर्वे समुद्रे योनी रात्रिरेणम् पश्चान्महिमान् वजायत तस्यापरे समुद्रे योनिरेतौ वा अश्वम् महिमानावभितः सम्बभूवतर्हयो भूत्वा देवानवहद्वादीगन्धर्वानर्वासुरानश्वो मनुष्यान् समुद्रे एवास्य बन्धुः समुद्रो योनिः उषा वा अश्वस्य मेध्यस्य शिरः सूर्यश्चक्षुर्वातः प्राणो ज्ञातमग्निर्वैश्वानरः संवत्सर अश्वस्य मेध्यस्य द्यौः पृष्ठमन्तरिक्षमुदरम् पृथिवीपाजस्य दिशः पार्श्वे अवान्तरदिशः परिषवर्तवोऽङ्गानि मासाश्चार्धमासाश्च पर्वाण्यहोरात्राणि प्रतिष्ठा नक्षत्राण्यस्थीनि नागोमाद्यसान्योवध्यज्ञसिकता सिन्धवो गुदायकृच्चक्लो मानश्च पर्वता ओषधयश्च वनस्पतयश्च लोमान्युद्यन्पूर्वार्धोनिम् लोचन् जघना यद्विजृम्भते तद्विद्योतते यद्विधूनुते तत्स्तनयति यन्मेहति तद्वर्षति वा वेपास्य वापे अहर्वा अश्वम् पुरस्तान्महिमान् वजायत तस्य पूर्वे समुद्रे योनी रात्रिरेणम् पश्चान्महिमान् वजायत तस्यापरे समुद्रे योनिरेतौ वा अश्वम् महिमानावभितः सम्बभूवतर्हयो भूत्वा देवानवहद्वादीगन्धर्वानर्वासुरानश्वो मनुष्यान् समुद्रे एवास्य बन्धुः समुद्रो योनिः उषा वा अश्वस्य मेध्यस्य शिरः सूर्यश्चक्षुर्वातः प्राणो ज्ञातमग्निर्वैश्वानरः संवत्सर अश्वस्य मेध्यस्य द्यौः पृष्ठमन्तरिक्षमुदरम् पृथिवीपाजस्य दिशः पार्श्वे अवान्तरदिशः परिषवर्तवोऽङ्गानि मासाश्चार्धमासाश्च पर्वाण्यहोरात्राणि प्रतिष्ठा नक्षत्राण्यस्थीनि नागोमाद्यसान्योवध्यज्ञसिकता सिन्धवो गुदायकृच्चक्लो मानश्च पर्वता ओषधयश्च वनस्पतयश्च लोमान्युद्यन्पूर्वार्धोनिम् लोचन् जघना यद्विजृम्भते तद्विद्योतते यद्विधूनुते तत्स्तनयति यन्मेहति तद्वर्षति वा वेपास्य वापे
अहर्वा अश्वं पुरस्तान् महिमान् वजायत तस्य पूर्वे समुद्रे योनी रात्रिरेणं पश्चान् महिमान् वजायत तस्यापरे समुद्रे योनिरेतौ वा अश्वं महिमानावभितः सम्बभूवतर्हयो भूत्वा देवानवहद्वादीगन्धर्वानर्वासुरानश्वो मनुष्यान् समुद्रे एवास्य बन्धुः समुद्रो योनिः Mantra 1. Om. The head of the sacrificial horse is the dawn, its eye the sun, its vital force the air, its open mouth the fire called Vaishvanara, and the body of the sacrificial horse is the year. Its back is heaven, its belly the sky, its hoof the earth, its sides the four quarters, its ribs the intermediate quarters, its members the seasons, its joints the months and fortnights, its feet the days and nights, its bones the stars, and its flesh the clouds. Its half-digested food is the sand, its blood vessels the rivers, its liver and spleen the mountains, its hairs the herbs and trees, its forepart is the ascending sun, its hind part the descending sun. Its yawning is lightning, its shaking the body is thunder, its making water is raining, and its neighing is voice. Mantra 2. The gold vessel called Mahiman in front of the horse, which appeared about it, that is, pointing it out, is the day. Its source is the eastern sea. The silver vessel called Mahiman behind the horse, which appeared about it, is the night. Its source is the western sea. These two vessels called Mahiman appeared on either side of the horse. As a Haya, it carried the gods, as a Vajin, the celestial minstrels, as an Arvan, the Asuras, and as an Ashva, men. The Supreme Self is its stable, and the Supreme Self, or the sea, its source.